ओम श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याक्तम् इष्णन्निखाणामुम् इखाण सर्वलोकम् इखाण विद्युद्दाम समप्रभां मृगपति स्कन्दस्थितां भीषणां कन्याभिः करवालखेटविलसद्धस्ताभिरासेवितां हस्तैश्चक्रगदासिखेट विशिखांश्चापङ्गुणन्तरजनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि त्वां गन्धर्वा अखडौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघधे सोमो राजा विद्वान्यक्ष्मादमुच्यत। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि। कुलायिनी घृतवती पुरन्धिः स्योने सीदसदने पृथिव्याः अभित्वा रुद्रावसवो गृह्णन्त्विमा ब्रह्मबीभिः सौ भगायाश्विनाध्वर्जु साधयतामिहत्वा हरिद्रादि सकल सौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि। ऋतुकालोद्भव पुष्पं समर्पयामि। ओखधीः प्रतिबोधत्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजद्वरीर्विरुधः पारैष्वाहा ऋतुकालोद्भव पुष्पाणि समर्पयामि। सायंकाले नैवेद्यः